इंद्रो वृद्धश्रवाः स्वस्ति नः पूर्वा विश्व वेदाः स्वस्ति नस्तारक्षु अरिष्टनेमिः स्वस्ति नो यश भद्रधरादो वृद्धश्वामनु तः मातरः शुभं श्रावणो वितरेषु यमयः यवने जीवामणवः सूर चक्षुषविशोणो देव अवरागमनिहावरं गणवे तृणयामदेवावदं भक्ष्यमाक्ष वियजत्राहायिरैरैरं कैतुवां शस्तणा भद्रसे महिदेवैतं यदायुः शतमेन शरदो यन्त्यदेवायत्राणजरा जगसन्दनुनाम पुत्रासु जगत्रभिधरो भवन्ति मानम् अध्यारेकदागान्तो अलिदेवरतिरन्दरिक अतिदृर्माता सविता सपुत्रः विश्वे देवादितिमन्दजना अदितिर्जातमादेतिर्जन्दिकम् ॐ देवो शान्तिरन्तरिक्षकम् शान्तिः पृथिवी शान्तिरावः शान्तिरोपदयः शान्तिः वनस्पतयः